श्रीगणपतिस्तवः ऋषिर्वाच अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णं परं निर्गुणं निर्विशेषं निरीहम् परब्रह्मरूपं गणेशं भजेम गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेम जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशं परब्रह्मरूपं गणेशं भजेम रजो योगतो ब्रह्मरूपं श्रुतिघ् सदा कार्यशक्तं हृदाचिन्त्यरूपं जगत्कारणं सर्वविद्यानिदानं परब्रह्मरूपं गणेशं नतास्मः सदा सत्ययोग्यं मुदा क्रीडमानं सुरारिन्हरन्तं जगत्पालयन्तम् अनेकावतारं निजज्ञानारं सदा विश्वरूपं गणेशं नमामः तमो योगिनं रुद्ररूपं त्रिनेत्रं जगद्धारकं तारकं ज्ञानहेतुम् अनेकागमयि ज्ञजनं बोधयन्तम् सदा सर्वरूपं गणेशं नमामः तमस्तो स्तोमाहारं जनाज्ञानहारं त्रैवेदसारं परब्रह्मसारं मुनिज्ञानकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः निजैरोषधिस्तर्पयन्तं करादैः सुरौघाङ्कलाभिः कलाभिः सुधाविनीभिः दिनेषां सुसन्तापारं द्विजेशं शशाङ्कस्वरूपं गणेशं न प्रकाशस्वरूपं विकारादिहेतुं कलाधाररूपम् अनेकक्रियानेकशक्तिस्वरूपं सदाशक्तिरूपं गणेशं नमामः मा, प्रधानस्वरूपं मातत्त्वरूपं धराचारिरूपं दिगीशादिरूपं असस्सस्त्वरूपं जगद्धेतुरूपं सदा विश्वरूपं गणेशं नतः स्म त्वदीये मनस्तापयेन्द्र एदङ्ग्रियुग्मे जनो विज्ञसङ्घातपीडां लभेत लसत् विशाले स्थितोऽयम् जनोद्वान्तपीडं कथं वा लभेत वयं रामितः सर्वधा ज्ञानयोगा दलब्धास्तवाङ्ग्रीं बहून्वर्षपूगान् इदानीमवाप्तास्तमये वैवाप्रसादा प्रपन्नान् सदा पाहि विश्वं एवं स्तुतो गणेशस्तु सन्तुष्टो भून्मह मुने कृपया परयोपेतोभिधातुमुपचक्रमे